स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ फालनेत्रसुधाय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः कृत्तिकासूनवे नमः ॐ शिखिवाहनाय नमः ॐ दिशद्भुजाय नमः ॐ ्यशन्नेत्राय नमः ॐ शक्तिधराय नमः ॐ पिशिदाशप्रपञ्चनाय नमः ॐ तारकासुरसंहारिणे नमः ॐ यक्षोफलविमर्धनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः ॐ सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापदे नमः ॐ ॐ प्राज्ञाय नमः ॐ नमः ॐ भक्तवत्सलाय नमः ॐ उमासुधाय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः ॐ सेनानये नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मचाय नमः ॐ शिवस्वामिने नमः ॐ गणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्दशक्त्यये नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुधाय नमः ॐ शिरोद्भूताय नमः ॐ आहूदाय नमः ॐ पावकात्मजाय नमः ॐ जृम्बाय नमः ॐ विजृम्बाय नमः ॐ उजृम्बाय नमः ॐ कमलाननसंस्तुताय नमः ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुमनोहराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ अहस्पदे नमः ॐ अग्निगर्भाय नमः ॐ शमीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारि नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ वासवाय नमः ॐ उग्रवेशप्रदाय नमः ॐ पूषणे नमः ॐ नमहा। गवस्थिने नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधराय नमः ॐ मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करीसुधाय नमः ॐ विश्वुयोनये नमः ॐ अमयात्मने नमः ॐ तेजोनिदये नमः ॐ अनामयाय नमः ॐ परमेष्टिने नमः ॐ परब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विराट् सुधाय नमः ॐ पुळिन्दकन्याभर्त्रे नमः ॐ महासारस्वतवृद्धाय नमः ॐ आश्रिधाखिलदात्रे नमः ॐ चौरज्ञाय नमः रोगनाशनाय नमः ॐ अनन्दमूर्ते नमः ॐ आनन्दाय नमः ॐ शिखण्डीकृतकेदनाय नमः ॐभाय नमः ओम् परमढम्भाय नमः ॐ महाढम्भाय नमः ॐ वृषाकवये नमः ॐ कारणोपातदेहाय नमः ॐ कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ॐ प्राणायामपरायणाय नमः ॐ वृत्तहन्त्रे नमः ॐ वीरज्ञाय नमः ॐ रक्तश्यामकलाय नमः ॐ महदे नमः ॐ सुब्रह्मण्याय नमः ॐ ग्रहप्रीताय नमः ॐ ब्रह्मण्याय नमः ॐ ब्रह्मणप्रियाय नमः ॐ वंशवृद्धिकराय नमः ॐ वेदवेद्याय नमः ॐ अक्षयफलप्रदाय नमः ॐ मयूरवाहनाय नमः